त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथन सविलम्बे तेन वस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनम् ऐक्षिकाख्यम् ईशां बभूवुः अनधिगतनिदाख क्रौर्यवृन्दावनान्दात् बहिरिदमुपयाता काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसर विसरदम्भस्याकुला स्तम्भमापुः तदनु सहसहायैर्दूरमन्विष्य शौरी गलितसरणिमुञ्चारण्यसञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमानेतु मारात् त्वयि गतवतिः सर्वदोऽग्निर्जृम्भे सकलहरितिदीप्ते घोरभाङ्गारभीमे शिखिनि विहितमार्गा अर्थदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेघम् अलमलमतिभीत्या सर्वतो मीलयध्वम् दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनु तव दहनोऽसौ कुत्र मुञ्चाडवीसा सपदि ववृतिरेते हन्दभाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्दे प्राचर पाटलादिप्रसवनिकरमात्र ग्राह्यकर्मानुभावे त्वयि विमुखमिवोच्चैस्तापभारं वहन्तम् तव भजन वदन्त पङ्गमुच्चोषयन्तम् तव भुजवदुदञ्जत् भूरि तेज प्रवाहम् तव समयमनैशीर्यामुनेषु स्थलेषु तदनु जलदजालैस्त्वद्वपुस्तुल्यभाभिर्विकसदमलविद्युत्पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासीव्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेकाकाकुभिस्तोत्रकारी स्फुटकुडजकदम्बस्तोमपुष्पाञ्जलिञ्च प्रविदतदनुभीजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्दे चारु सञ्जारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।